स्वायतने मनीषया इह प्रजा विश्वरूपारमन्ताम् अग्निं गृहपतिमभिसम्मदानाः ताः पूर्वः परिगृह्णामि। स्वायतने मनीषया इह प्रसवो विश्वरूपारमन्ताम् अग्निं गृहपतिमभिसम्मदानाः तान् पूर्वः परिगृह्णामि। स्वायतने मनीषया अयं पितॄणामग्निः अवाढव्या तं पूर्वः परिगृह्णामि। हविषन्नः पितं करत् अजस्रन्तागुं सदापालाः विजयभागं समिन्दधात् अग्ने दीदाय मे सभ्य विजित्ति शरदः शतम् अन्नमावसतीयम् अभिधराणि शरदः शतम् आवसते श्रियं मन्त्रम् अहिर्भद्रियो नियच्छत इदमहमग्निर्ज्येष्ठेभ्यः वसुभ्यो यज्ञं प्रब्रवीमि। इदमहमिन्द्रज्येष्ठेभ्यः रुद्रेभ्यो यज्ञं प्रब्रवीमि। इदमहं वरुणज्येष्ठेभ्यः आदित्येभ्यो यज्ञं प्रब्रवीमि। पयस्वती रोषधयः।